श्रीगणेशाय नमः। अथ श्री एकादशमुखी हनुमत् कवचम्। लोपामुद्रा उवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच। नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तन जपात् सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयति चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तन जपात् सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयति चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात् सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयति चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात्सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयति चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सौनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात्सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात् सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्। लोपामुद्रा उवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच। नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु। जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात्सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सौनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात्सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयति चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सौनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात् सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात्सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर। लोपामुद्रा उवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच। नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमुहत् चतुरानन भासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यै कादशवक्त्रस्य धीमतः। हनुमत्स्तुतिमन्त्रस्य सौनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोऽनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। क्षं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माम् आग्नेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैरऋत्यां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यम् ऐशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवम् आवर्तनजपात्सुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामतिमुदा स्वभर्तुः।